उवाच नन्दस्त्वात्मज उत्पन्ने जाताह्लादो महामनाः आहूय विप्रान् वेदज्ञान् स्नातः शुचिरलङ्कृतः वाचयित्वा स्वस्त्ययनं जातकर्मात्मजस्य वै कारयामास विधिवत् पितृदेवार्चनं तथा धेनूनां नियुते प्रादाद् विप्रेभ्यः समलङ्कृते तिलाद्रीन् सप्तरत्नौघ शातकौम्भाम्बरावृतान् कालेन स्नानशौचाभ्यां संस्कारैस्तपसेज्यया शुध्यन्ति दानैः सन्तुष्ट्या द्रव्याण्यात्मात्मविद्यया सौमङ्गल्यगिरो विप्राः सूतमागधवन्दिनः गायकाश्च जगुर्ने दुर्भेर्यो दुन्दुभयो मुहुः व्रजः संमृष्टसंसिक्तद्वाराजिरगृहान्तरः चित्रध्वजपताकास्रक्चैलपल्लवतोरणैः गावो वृषा वत्सतरा हरिद्रातैलरूषिताः विचित्रधातुबर्हस्रग्वस्त्रकाञ्चनमालिनः महार्हवस्त्राभरणकञ्चुकोष्णीषभूषिताः गोपाः समाययुराजन्नानोपायनपाणयः गोप्यश्चाकर्ण्यमुदिता यशोदाया सुतोद्भवम् आत्मानं भूषयाञ्चक्रुर्वस्त्राकल्पाञ्जनादिभिः नवकुङ्कुमकिञ्जल्कमुखपङ्कजभूतयः बलिभिस्त्वरितं जग्मुः पृथुश्रोण्यश्चलत्कुचाः गोप्यः सुमृष्टमणिकुण्डलनिष्ककण्ठ्यश्चित्राम्बराः पथिशिखाच्युतमाल्यवर्षाः नन्दालयं सवलया व्रजतिर्विरेजुर्व्यालोलकुण्डलपयोधरहारशोभाः ता आशीषः प्रयुञ्जानाश्चिरं पाहीति बालके हरिद्राचूर्णतैलाद्भिः सिञ्चन्त्यो जनमुज्जगुः अवाद्यन्तविचित्राणि वादित्राणि महोत्सवे कृष्णे विश्वेश्वरे नन्ते नन्दस्य व्रजमागते गोपाः परस्परं हृष्टा दधिक्षीरघृताम्बुभिः आसिञ्चन्तो विलिम्पन्तो नवनीतैश्च चिक्षिपुः नन्दो महामनास्तेभ्यो वासोऽलङ्कारगोधनं सूतमागधवन्दिभ्यो यन्ये विद्योपजीविनः तैस्तैः कामैरदीनात्मा यथोचितमपूजयत् विष्णोराराधनार्थाय स्वपुत्रस्योदयाय च रोहिणी च महाभागा नन्दगोपाभिनन्दिता व्यचरद्दिव्यवासहस्रकण्ठाभरणभूषिता तत आरभ्य नन्दस्य व्रजः सर्वसमृद्धिमान् हरिर्निवासात्मगुणैरमा क्रीडमभून्द्रुप। लोग मेरे पास आते और कहते हैं मार्केट में जॉब नहीं है, जॉब